वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां ईपीजी पाठशालायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अतिथिप्राध्यापकरूपेण कार्यरतः अस्मि। इदानीं वयं तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ऋलुवर्णयोर्मितः सावर्ण्यं वाच्यम् एतान् विषयान् अधिकृत्य अस्मिन् पाठे पठामः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य अर्थः ऋलुवर्णयोर्मितः सावर्ण्यं वाच्यम् अनयोर्विषये स्पष्टप्रतिपत्तिः। तदुत्तरं ऋलुवर्णयो सावर्ण्यं वाच्यम् इत्यत्र कथं विग्रहः कर्तव्यः इत्यस्मिन् विषये स्पष्टता। तथा नाज्झलौ इति सूत्रं किमर्थम् आरब्धम् इति तत्प्रयोजनम् अधिकृत्य अस्मिन् पाठे स्पष्टीभविष्यति। नाज्झलौ इत्यत्र दीर्घप्रश्लेषः किमर्थः, तथा नाज्झलौ इति सूत्रं कथं प्रत्याख्यातम् इत्येते विषयाः अत्र पाठे चर्च्यन्ते। आदौ विषयवस्तुपरिचयं ददामि। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं पाणिनिना विरचितं दृश्यते अष्टाध्याय्यां। तेन सूत्रेण येषां वर्णानाम् उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद्द्वयं समानं दृश्यते तेषां वर्णानां परस्परं सवर्णसंज्ञा विधीयते अनेन सूत्रेण। तथा च अकारस्य आकारेण सह इकारस्य ईकारेण सह स्थानाभ्यन्तरप्रयत्नसाम्यदर्शनात् तयोः परस्परं सवर्णसंज्ञा सिद्ध्यति। एवं रीत्या ऋकारलकारयोः आभ्यन्तरप्रयत्नसाम्येपि विवृताभ्यन्तरप्रयत्नसाम्येपि स्थानभेदात् ऋकारलकारयोः सवर्णसंज्ञा अप्राप्ता दृश्यते। अतः वार्तिकम् आरब्धं ऋलुवर्णयोर्मितः सावर्ण्यं वाच्यम् इति वार्तिककारेण। अस्तु, तर्हि समानस्थानाभ्यन्तरप्रयत्नवतां वर्णानां सवर्णसंज्ञां विधाय किं साधितम् इति प्रश्ने जाते अकारस्य आकारेण इकारस्य ईकारेण सह एवं अन्येषां वर्णानाम् अन्यैः वर्णैः सह सवर्णसंज्ञायाः सत्वात् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण अन्वर्णानां स्वसवर्णग्राहकत्वं बोध्यते। तेन अच्प्रत्याहारप्रविष्टदीर्घप्लुतवर्णानामपि अच्प्रत्याहारघटकैः अकारादिभिः वर्णैः ग्रहणं भवति। तद्वारा अच्प्रत्याहारप्रविष्टदीर्घप्लुतवर्णानामपि अत्संज्ञा सिद्ध्यति इति महत्प्रयोजनं सिद्ध्यति। एवञ्च तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण विहितायाः सवर्णसंज्ञायाः अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रबलेन अनिष्टापत्तिश्च प्राप्यते। तेन केचन दोषाश्च प्रसक्ताः वर्तन्ते। तद्वारणाय पाणिनिना नाज्झलौ इति सूत्रम् आरब्धम्। नाज्झलौ इति सूत्रं तावत् सवर्णसंज्ञानिषेधकं सूत्रम्। तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण अतिप्रसक्त सवर्णसंज्ञावारणं प्रकारान्तरेण सम्पाद्य नाज्झलौ इति इदं सूत्रं प्रत्याख्यातं च भाष्ये। तदेतत् सर्वम् अत्र प्रबन्धे निरूप्यते। अत्र विषये अत्र पाठे प्रधानभूताः विषयबिन्दवः चत्वारः वर्तन्ते। प्रथमस्तावत् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रार्थविचारः। द्वितीयः अंशः वर्णानां स्थानानि आभ्यन्तरप्रयत्नश्च। तृतीयः अंशः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य उदाहरणम्। ततः परं ऋलुवर्णयोर्मितः सावर्ण्यं वाच्यम् इति वार्तिकस्य आवश्यकता। ऋलुवर्णयोर्मितः सावर्ण्यं वाच्यम् इति वार्तिकारम्भः किमर्थम् इति अत्र चर्च्यते। तदुत्तरं ऋलुवर्णयोः इति शब्दे कः विग्रहः कर्तव्यः, कः समासः आश्रितः इत्यस्मिन् विषये च चर्च्यते।
तृतीयः प्रधानभूतः अंशः भवति नाज्झलौ इति सूत्रम्। तत्र अंतर्भूताः षडंशाः वर्तन्ते चर्चनीयाः। प्रथमः अंशस्तावत् नाज्झलौ सूत्रारम्भः, द्वितीयः अंशः नाज्झलौ सूत्रार्थः, तृतीयः अंशः भवति आकारप्रश्लेषः किमर्थं तत्र, आकारप्रश्लेषे लिङ्गं किम् इति चतुर्थः अंशः, नाज्झलौ इत्यत्र प्लुतप्रश्लेषोऽपि वर्तते इति अयं पञ्चमः अंशः। अथ षष्ठः अंशः भवति नाज्झलौ इत्यत्र प्लुतप्रश्लेषे लिङ्गम्। तदुत्तरम् अन्तिमः अंशः प्रधानभूतः अंशः चतुर्थः अंशः भवति नाज्झलौ सूत्रप्रत्याख्यानं। कथमिदं सूत्रं प्रत्याख्यातं भाष्यकारेण, एतत् सर्वम् अत्र पाठे निरूप्यते। इत ऊर्ध्वं पाठे प्रविशामः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य अर्थः कः इति पश्यामः। तुल्यास्य प्रयत्नं सवर्णम् इति पदच्छेदः पदद्वयं वर्तते अस्मिन् सूत्रे। षड्विधेषु सूत्रेषु इदं संज्ञासूत्रं भवति। सवर्णसंज्ञा विधीयते अनेन सूत्रेण। तुल्यास्य प्रयत्नम् इति शब्दस्य विग्रहम् आदौ पश्यामः। प्रकृष्टः यत्नः प्रयत्नः। प्रयत्नो नाम वर्णोच्चारणसहायकभूतः यत्नः इत्यर्थः। स च यत्नः द्विविधः, आभ्यन्तरः यत्नः, बाह्यश्च यत्नः। अत्र प्रयत्नशब्देन आभ्यन्तरप्रयत्नः गृह्यते। तस्यैव बाह्यप्रयत्नापेक्षया प्रकृष्टत्वात्। आभ्यन्तरप्रयत्नस्य कथं प्रकृष्टत्वं बाह्यप्रयत्नापेक्षया इति चेत् आभ्यन्तरप्रयत्नः वर्णोच्चारणप्राक्कालिकः, बाह्यप्रयत्नस्तु वर्णोच्चारणसमकालिकः इति कारणात् बाह्यप्रयत्नापेक्षया आभ्यन्तरप्रयत्नः प्रकृष्टः भाति। अतः प्रयत्नशब्देन अत्र आभ्यन्तरप्रयत्न एव गृह्यते। एवं च प्रकृष्टो यत्नः प्रयत्नः, प्रयत्नशब्दस्य अर्थो भवति आभ्यन्तरप्रयत्नः इति। ततः परम् आस्ये भवम् आस्यम्। अत्र आस्यशब्दस्य मुखमित्यर्थः। च मुखे भवम् इत्यर्थः आयाति आस्यशब्दस्य। अत्र आस्यशब्दः मुखार्थकः। तस्मात् मुखार्थकात् आस्यशब्दात् भवार्थे शरीरावयवाद् यत् इति सूत्रेण यत्प्रत्ययः कृतो दृश्यते। यत्प्रत्यये कृते आस्यशब्दात् आस्ये भवम् इति आस्ये इति सप्तम्यन्तात् यत्प्रत्यये कृते आस्य ङीय इति स्थिते तद्दितान्तत्वात् प्रातिपदिकसंज्ञायां सुब्लुकि आस्य य इति स्थिते तत्र यकारादिप्रत्ययस्य परत्वेन वर्तमानत्वात् आस्यशब्दस्य भसंज्ञा। तद्वारा आस्यशब्दे वर्तमानः यः यकारोत्तरवर्ती अकारः तस्य अकारस्य यस्येति च इति सूत्रेण लोपः। तर्हि आस्यु य इति जाते तत्र विद्यमानस्य प्रकृत्यवयवस्य यकारस्य हलोयमाममिलोपः इति सूत्रेण लोपे पुनः आस्यशब्दः निष्पद्यते। एवं निष्पन्नस्य आस्यशब्दस्य मुखे विद्यमानम् इत्यर्थः। तथा च मुखे वर्णोच्चारणस्थानानि वर्तन्ते। अतः सूत्रोपात्त आस्यशब्देन वर्णोच्चारणस्थानानि गृह्यन्ते। आस्यं च प्रयत्नश्च आस्यप्रयत्नौ, तुल्यं च तुल्यश्च तुल्यौ। तुल्यौ आस्यप्रयत्नौ ययोः वर्णयोः तद्वर्णद्वयं तुल्यास्य प्रयत्नम् इति। इत्थं तुल्यास्य प्रयत्नं शब्दस्य विग्रहः आगतः। बहुव्रीहिसमासः कृतः दृश्यते। तुल्यौ आस्य प्रयत्नौ ययोः वर्णयोः तद्वर्णद्वयं तुल्यास्य प्रयत्नम् इति। एवं च ययोः द्वयोः वर्णयोः उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च समानः तयोः वर्णयोः परस्परं सवर्णम् इति संज्ञा भवति इति अर्थः सिद्ध्यति अस्य सूत्रस्य। एतदुत्तरं सूत्रार्थं श्रुत्वैव अस्माकं मनसि सद्यः प्रश्नः उदयात्, केषां वर्णानां किं किम् उच्चारणस्थानं, के आभ्यन्तरप्रयत्नाः इति ज्ञातव्याः। तदानीमेव
केषां केषां वर्णानां परस्परं सवर्णसंज्ञा अस्ति इति ज्ञातुं शक्यते। अतः इदानीं वर्णानां स्थानानि आभ्यन्तरप्रयत्नश्च कथ्यते। अकुह विसर्जनीयानां कण्ठः, इचुयशानां तालु, ऋटुरसानां मूर्धा, लितुलसानां दन्ताः, उपूपध्मानीयानाम् ओष्ठौ, ञमङणनानां नासिका च, एदैतो कण्ठतालु, ओदौतो कण्ठोष्ठं, वकारस्य दन्तोष्ठं, जिह्वामूलीयस्य जिह्वामूलं, नासिकानुस्वारस्य इति स्थानानि। इत्थं सिद्धान्तकौमुद्यां केषां वर्णानां कानि कानि स्थानानि इति निरूपितानि। तदेतदत्र इतोपि स्पष्टीकृत्य उच्यते। अकुह विसर्जनीयानां कण्ठः। अ इत्युक्ते 18 अकाराः, कु इत्युक्ते कवर्गः, ह हकारः तथा विसर्गः। 18 अकाराणां कवर्गे वर्तमानानां वर्णानां हकारस्य विसर्गस्य च उच्चारणस्थानं भवति कण्ठः। ततः परम् इचुयशानां तालु। इ शब्देन 18 इकाराः गृह्यन्ते। चु शब्देन चवर्गे वर्तमानाः वर्णाः यकारः शकारः। एतेषां वर्णानां तालु उच्चारणस्थानं भवति। ऋटुराशानां मूर्धा। ऋ इत्यनेन 18 ऋकाराः। टु शब्देन टवर्गः, रेफः शकारः। एतेषां वर्णानां मूर्धा उच्चारणस्थानं भवति। लितुलसानां दन्ताः। ल इत्यनेन 12 लिकाराः। लिकारस्य दीर्घाभावात् ह्रस्वप्लुतयोरेव सत्वात् तत्र लिशब्देन 12 लिकाराणां ग्रहणं भवति। तु शब्देन तवर्गः, लशब्देन लकारः, सकारः। एतेषां वर्णानां दन्ताः उच्चारणस्थानं भवन्ति। उपूपध्मानीयानाम् ओष्ठौ। 18 उकाराणां, पु पवर्गगतवर्णानाम्, उपध्मानीयस्य च ओष्ठौ उच्चारणस्थानं भवति। ञमङणनानां नासिका च। ञमङण एतेषां पञ्चवर्णानां नासिका उच्चारणस्थानं भवति। अत्र पंक्तौ नासिका च इति च शब्दः अतिरिक्तः श्रूयते, यद् अन्यत्र न श्रूयते। अतः अत्र च शब्देन एतेषां वर्णानां तत्तद्वर्गानुसारं तत्तत् स्थानमपि बोध्यं। यथा ञ इति वर्णः चवर्गे प्रविष्टो वर्तते। अतः इचुयशानां तालु इत्युक्तत्वात् चवर्गे अन्तर्भूतः ञकारः तालव्योऽपि भवति, नासिक्यश्च भवति। एवं मकारः पवर्गे अन्तर्भूतः इति कारणात् मकारस्य उच्चारणस्थानं ओष्ठौ अपि भवतः, नासिका च भवति। एवं ङकारस्य उच्चारणस्थानं कण्ठः, नासिका च। नकारस्य उच्चारणस्थानं मूर्धा, नासिका च। नकारस्य उच्चारणस्थानं दन्ताः भवन्ति, नासिका च भवति। एवं रीत्या एतद्बोधनायैव अत्र च शब्दः एकः अतिरिक्तः योजितः वर्तते। एदैतोः कण्ठतालु। एकारैकारयोः कण्ठतालु उच्चारणस्थानम्। ओदौतो कण्ठोष्ठम्। ओकार उकारयोः कण्ठोष्ठम् उच्चारणस्थानं। वकारस्य दन्तोष्ठम्। वकारस्य उच्चारणस्थानं भवति दन्तोष्ठम्। जिह्वामूलीयस्य जिह्वामूलं। को नाम जिह्वामूलीयः, को नाम उपध्मानीयः इति अग्रे निरूप्यते। नासिकानुस्वारस्य, अनुस्वारस्य उच्चारणस्थानं नासिका भवति। इत्येवं रीत्या केषां केषां वर्णानां किं किं स्थानमिति दृष्टम्। इतः परं वर्णानाम् आभ्यन्तरप्रयत्नः कः इति पश्यामः। स च आभ्यन्तरप्रयत्नः चतुर्विधः दृश्यते। के ते? स्पृष्टः, ईषत्स्पृष्टः, विवृतः, संवृतः इति। तर्हि स्पृष्टः इत्याभ्यन्तरप्रयत्नः केषां वर्णानाम् इति चेत् स्पर्शवर्णानां। के ते स्पर्शसम्यकाः वर्णाः इति चेत् कादयोः मावसानाः। ककारमारभ्य मकारपर्यन्तं ये वर्णाः सन्ति, अर्थात् पञ्चवर्गाः सन्ति। कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः इति। एतेषां पञ्चवर्गाणां ये वर्णाः, तेषां ककारमारभ्य मकारपर्यन्तानां वर्णानां स्पर्शः इति संज्ञा। एवं च स्पर्शसंज्ञकानाम् एतेषां वर्णानां 25 वर्णानां स्पृष्टः आभ्यन्तरप्रयत्नो भवति। अन्तस्थानां वर्णानाम् ईषत्स्पृष्टः आभ्यन्तरप्रयत्नो भवति। के ते अन्तस्थाः? यरळवाः अन्तस्थसंज्ञकाः भवन्ति।
ऊष्मवर्णानां स्वरवर्णानां च विवृतः आभ्यन्तरो प्रयत्नो भवति। के ते ऊष्माणः वर्णाः? शा श साः एते वर्णाः ऊष्मसंज्ञकाः भवन्ति। ऊष्मवर्णानां स्वरवर्णानां च विवृतः आभ्यन्तरप्रयत्नः भवति। तर्हि के ते ऊष्मवर्णाः? शा श साः वर्णाः ऊष्मसंज्ञकाः भवन्ति। अच् प्रत्याहारगृहीताः वर्णाः एव स्वरसंज्ञकाः भवन्ति। तथा च अज्वर्णानां शा श साः एतेषां वर्णानां विवृतः आभ्यन्तरप्रयत्नः भवति इति सिद्धः। ततः परं संवृतः आभ्यन्तरप्रयत्नः अवशिष्टः। सः कस्य इति चेत् ह्रस्वस्य अवर्णस्य, तदपि प्रयोगे श्रूयमानस्य ह्रस्वस्य अवर्णस्य संवृतः इति आभ्यन्तरप्रयत्नः भवति। तथा च केषां वर्णानां किं किं स्थानं, के आभ्यन्तरप्रयत्नाः इति च दृष्टाः। तर्हि इदानीम् उदाहरणमुखेन वयं पश्यामः कस्य केन वर्णेन सह सवर्णसंज्ञा भवितुमर्हति इति। अत्र केषां केषां वर्णानां सवर्णसंज्ञा इति उदाहरणमुखेन निरूप्यते। अकारस्य आकारेण सह सवर्णसंज्ञा अस्ति। कारणं किम्? अकारस्य आकारस्य च कंठस्थानम् उच्चारणस्थानं भवति। आभ्यन्तरप्रयत्नश्च विवृतः। अतः अकाराकारयोः कंठस्थानसाम्यात् विवृताभ्यन्तरप्रयत्नैक्याच्च अस्तितयोः वर्णयोः सवर्णसंज्ञा। एवं इकारस्य ईकारेण सह उकारस्य ऊकारेण सह सवर्णसंज्ञा अस्ति। एवं अन्यत्रापि बोध्यम्। एवं ह्रस्ववर्णानां प्लुतवर्णैः सह च स्थानसाम्यात् विवृताभ्यन्तरप्रयत्नैक्याच्च सवर्णसंज्ञा बोध्या। अकार ककारयोः सवर्णसंज्ञा नास्ति। अकारस्य उच्चारणस्थानं कण्ठः, ककारस्य च उच्चारणस्थानं कण्ठः। यद्यप्यनयोः वर्णयोः उच्चारणस्थानं कण्ठ एव इति कण्ठस्थानसाम्यमस्ति, तथापि आभ्यन्तरप्रयत्नभेदः वर्तते अनयोः। अकारस्य विवृतः आभ्यन्तरप्रयत्नः, ककारस्य स्पृष्टः आभ्यन्तरप्रयत्नः। अतः प्रयत्नभेदात् अनयोः वर्णयोः सवर्णसंज्ञा नास्ति। एवं अकारस्य इकारेण सह च न सवर्णसंज्ञा। अकारस्य यो आभ्यन्तरप्रयत्नः विवृतः स एव आभ्यन्तरप्रयत्नः इकारस्यापि। अज्वर्णानां विवृताभ्यन्तरप्रयत्नः इत्युक्तत्वात् अकारस्य इकारस्य च अच्त्वात् तयोः विवृताभ्यन्तरप्रयत्नत्वात् उभयोः प्रयत्नसाम्यं वर्तते। परन्तु अनयोः स्थानभेदात् तयोः सवर्णसंज्ञा नास्ति। अकारः कण्ठ्यः, इकारः तालव्यः। अतः अकारस्य इकारस्य च स्थानभेदात्, कण्ठतालुस्थानभेदात् तयोः सवर्णसंज्ञा नास्ति। ककारस्य ख ग घ ङ एतैः स्ववर्गीयैः वर्णैः सह सवर्णसंज्ञा अस्ति। ककारस्य तैः वर्णैः सह कण्ठस्थानसाम्यं च वर्तते, स्पृष्टाभ्यन्तरप्रयत्नसाम्यं च वर्तते। अतः ककारस्य ख ख घ ङ एतैः स्ववर्गीयैः वर्णैः सह सवर्णसंज्ञा अस्ति। एवं ककारस्य चवर्गादिभिः अन्यवर्गीयैः वर्णैः सह सवर्णसंज्ञा नास्ति। तत्र स्पृष्टाभ्यन्तरप्रयत्नसाम्यस्य सत्त्वेऽपि स्थानभेदो वर्तते। कवर्गीयाः वर्णाः कण्ठ्याः भवन्ति, चवर्गीयाः वर्णाः तालव्याः भवन्ति। अतः कवर्गगतवर्णानां चवर्गगतवर्णानाम् आभ्यन्तरप्रयत्नसाम्ये दृष्टेऽपि स्थानभेदात् तेषां परस्परं सवर्णसंज्ञा नास्ति। एवं च सवर्णसंज्ञायाः प्रयोजनं किम् इति प्रश्ने अकस्सवर्णे दीर्घः अनुस्वारस्य ईपरसवर्णः इत्यादौ दृश्यते। अकस्सवर्णे दीर्घः इत्यस्य अयमर्थः, अकः परत्र यदा सवर्णः अच् भवति तदानीं पूर्वपरयोस्थाने दीर्घः एकादेशः कर्तव्यः इत्यर्थः आयाति। तर्हि उप इन्द्रः इत्यवस्थायाम् उप इत्यत्र पकारोत्तरवर्त्यकारः वर्तते, अक् प्रत्याहारान्तर्भूतः अकारः। ततः परत्र इकारः अस्ति। यद्यपि अकारात् परत्र अच् वर्तते, परन्तु सः अच् सवर्णः अच् न। अकार इकारयोः सवर्णसंज्ञा नास्ति। तत्र अकार इकारयोः प्रयत्नसाम्येऽपि स्थानभेदात् अकार इकारयोः सवर्णसंज्ञा नास्ति इति कारणात्, अकः परत्र सवर्णः अच् नास्ति इति कारणात् अत्र दीर्घस्य प्रसक्तिर्नास्ति। तर्हि कुत्र प्रवर्तेत? यत्र सवर्णः अच् परत्र वर्तते, अकः परत्र। तर्हि दैत्य अरिहि इत्यत्र यकारोत्तरवर्ती अकारः अक्,
ततः परत्र अरिशब्दावयवः अकारः परत्र वर्तते। अनयोः अकारयोः सवर्णसंज्ञा अस्ति। अकारस्य उच्चारणस्थानं कण्ठः, अतः उभयोः अकारयोः सवर्णसंज्ञा अस्ति, प्रयत्नसाम्यं च वर्तते अनयोः इति कारणात्। अतः अकः परत्र सवर्णः अच् अस्ति इति कारणात् तत्र दीर्घः प्रसज्यते, दैत्यारिः इति रूपं च सिद्ध्यति। अतः इदम् एकम् उदाहरणं भवति, सवर्णसंज्ञायाः सत्त्वे प्रयोजनं भवति। एतदुत्तरम् अत्र द्वितीयः विषयः भवति चर्चनीयः, ऋलुवर्णयोर्मितस्सावर्ण्यं वाच्यम् इति वार्तिकम् अधिकृत्य। किमर्थमिदं वार्तिकम् आरब्धं? तत्र ऋलुवर्णयोः इति शब्दस्य च विग्रहः कः इति विषयद्वयम् अधिकृत्य पश्यामः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण समान स्थानाभ्यंतर प्रयत्नवतां वर्णानां सवर्णसंज्ञा विहिता। परन्तु अत्र ऋकार लकारयोः सवर्णसंज्ञा तेन सूत्रेण अप्राप्ता वर्तते। कारणं किम्? ऋकारः मूर्धन्यः, लकारः दन्त्यः। अतः ऋकार लकारयोः विवृताभ्यंतर प्रयत्नसाम्येपि स्थानभेदात् सवर्णसंज्ञा नास्ति। तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण सवर्णसंज्ञा अप्राप्ता वर्तते। परन्तु इष्यते। अतः वार्तिककृता वार्तिकम् आरब्धं ऋलुवर्णयोर्मितस्सावर्ण्यं वाच्यम् इति। ऋकारलकारयोः परस्परं सवर्णसंज्ञा वक्तव्या इति तदर्थः। एवं च ऋकारलकारयोः सवर्णसंज्ञा अस्ति इत्यायाति। तत्प्रयोजनं किं? वासुप्यापिशलेः इत्यत्र उपसर्गाधृतिधातौ इत्यतः ऋति इत्यनुवर्तमाने उपलकारीयति इत्यत्र वासुप्यापिशले इत्यनेन सूत्रेण विकल्पेन वृद्धिः भवति। वृद्धौ कृतायाम् उपाल्कारीयति इति रूपं सिद्ध्यति। वासुप्यापिशले इति सूत्रेण पररूपं विकल्पेन विधीयते, तद्भावपक्षे वृद्धिः प्रवर्तते। वृद्धौ कृतायाम् उपाल्कारीयति इति रूपं सिद्ध्यति। एतदुदाहरणसिद्धिरेव। ऋकारलकारयोः सवर्णसंज्ञायाः विधानस्य किं प्रयोजनम् इति चेत्, वासुप्यापिशलेः इत्यत्र उपसर्गाधृतिधातौ इत्यतः ऋति इत्यनुवर्तमाने उपलकारीयति इत्यादौ वासुप्यापिशलेः इत्यनेन सूत्रेण विकल्पेन पररूपे प्राप्ते तदभावपक्षे वृद्धौ कृतायाम् उपाल्कारीयति इति रूपसिद्धिरेव। एवम् अन्येषां रूपाणां सिद्ध्यर्थं ऋकारलकारयोः सवर्णसंज्ञा वक्तव्या इति उच्यते। ततः परं ऋलुवर्णयोः इति शब्दस्य विग्रहः कः? वार्तिककृता वार्तिकं रचितं ऋलुवर्णयोर्मितस्सावर्ण्यं वाच्यं। तर्हि ऋलुवर्णयोः इत्यत्र कः समासः आश्रितः इत्यस्मिन् विषये चर्चा क्रियते। आच आच रलौ प्रथमः आशब्दः ऋ शब्दस्य प्रथमा विभक्ति एकवचने रूपं। द्वितीयः आशब्दः लृ शब्दस्य प्रथमा विभक्ति एकवचने रूपम्। आच आच इत्युक्ते ऋकारश्च लकारश्च इत्यर्थः। तथा च ऋल शब्दयोः द्वन्द्वसमासः कृतः। आच आच रलौ, रलौ च तौ वर्णौ ऋलुवर्णौ। रलौ च तौ वर्णौ ऋलुवर्णौ इत्यत्र कर्मधारय समासः आश्रितः। रलौ च तौ वर्णौ ऋलुवर्णौ तयोः ऋलुवर्णयोः इति प्रथमान्तानां विग्रहः अत्र बोध्यः। द्वन्द्वगर्भित कर्मधारय समासः अत्र बोध्यः। आ इति ऋल शब्दयोः प्रथमैकवचनान्तं रूपम्। ऋ सु ल सु इत्यलौकिक विग्रहे द्वन्द्वसमासे कृते सुब्लुकि ऋ ल इति जाते तस्य समासत्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां तदनन्तरम् औ प्रत्यये कृते ऋल औ इति जाते ऋलवर्णयोः मितस्सावर्ण्यं वाच्यम् इत्यनेन ऋकारलकारयोः सवर्णसंज्ञायां ऋल औ इति स्थिते अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे प्राप्ते ऋत्यकः ऋतिपरे अकः प्राग् प्रकृतिभावो भवति इत्यर्थकेन ऋत्यकः इति सूत्रेण प्रकृतिभावो भवति। अतः ऋकारलकारयोः सावर्ण्यसत्त्वेपि अत्र सन्धिर्नास्ति। ततः परं लकारस्य ऋतोङि सर्वनामस्थानयोः इति सूत्रेण गुणे कृते ऋ अल् औ इति जाते ऋकारस्य यनादेशे रलौ इति रूपं। रलौ च तौ वर्णौ ऋलुवर्णौ तयोः ऋलुवर्णयोः इति विग्रहः अत्र ज्ञेयः। अथवा अत्र अन्योपि विग्रहः संभवति। स च उश्च उल्च इति ऋलोः उहु इति ऋशब्दस्य षष्ठी एकवचनं
उल् इति लिशब्दस्य षष्ठी एकवचनं। तथा च उच्च उल्च रुलोः तयोः वर्णयोः रुलुवर्णयोः इति षष्ट्यन्तानां समासः बोध्यः। उः इति ऋषब्दस्य षष्ठी एकवचनं, उल् इति लिशब्दस्य षष्ठी एकवचनम्। अत्र कथं षष्ट्यन्तानां साक्षात् समासः कृतः इति प्रश्नः मनसि जायते। समासप्रकरणे सूत्रं वर्तते एकविभक्तिचा पूर्वनिपाते इति। तेन सूत्रेण अयं विषयः ज्ञापितो भवति परिनिष्ठितविभक्त्यन्तानामपि समासः कर्तुं शक्यः इति। तस्य सूत्रस्य कोऽर्थः? एकविभक्तिचा पूर्वनिपाते इति सूत्रस्य पूर्वनिपातभिन्ने कार्ये कर्तव्ये विग्रहे यन्नियतविभक्तिकं पदं तस्य उपसर्जनसंज्ञा भवति इति। एकविभक्तिशब्देन विग्रहे यद् अनियतविभक्तिकं पदं तस्य उपसर्जनसंज्ञा व्यावर्त्यते। सर्वदा विग्रह यदि प्रथमान्तपदानामेव स्यात् तर्हि अनियतविभक्तिकस्य पदस्य क्वापि विग्रहे असम्भवेन व्यावर्त्याभावात् एकविभक्ति इति पदं सर्वात्मना व्यर्थं स्यात्। अतः तद्व्यर्थं सत् परिनिष्ठितविभक्त्यन्तानामपि विग्रहो भवति इति ज्ञाप्यते। एवं सति ऋलुवर्णयोः इति शब्दे उश्च उल्च रुलोः तयोः वर्णयोः रुलुवर्णयोः इति षष्ट्यन्तेनापि विग्रहः सम्भवति। इतः परम् अस्मिन् पाठे तृतीयः अंशः चर्च्यते। तृतीयः अंशः भवति नाज्झलौ इति सूत्रम्। किमर्थम् इदं सूत्रम् आरब्धम् इति अस्मिन् पाठे चर्च्यमानः प्रथमः अंशः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण समानस्थानाभ्यन्तरप्रयत्नवतां वर्णानां सवर्णसंज्ञा विहिता। तेन अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोः च स्थानाभ्यन्तरप्रयत्नसाम्यात् परस्परं सवर्णसंज्ञा प्राप्ता वर्तते। तेषां वर्णानां परस्परं सवर्णसंज्ञायां सत्याम् अनुदितसवर्णस्य च प्रत्ययः इति ग्रहणकशास्त्रबलात् अकारशकारशकारसकाराणाम् अच्त्वं स्यात्। तेन अनिष्टरूपाणि सिद्धेयुः। अतः आदौ अणुदितसवर्णस्य च प्रत्ययः इति सूत्रस्य अर्थः ज्ञातव्यः, येन अत्र अनिष्टं प्रसज्यते इति अवगन्तुं शक्यते। को अर्थः तस्य सूत्रस्य? अविधीयमानः अण् उदिच्य स्वसवर्णानां वाचको भवति इति अणुदितसूत्रार्थः। यथा अण्प्रत्याहार प्रविष्टैः अकारादिभिः वर्णैः तत्प्रत्याहार अप्रविष्ट दीर्घप्लुतवर्णानाम् अणुदितसूत्रेण ग्रहणं भवति। अतः आदौ अणुदितसवर्णस्य च प्रत्ययः इति सूत्रस्य अर्थः ज्ञातव्यः। अविधीयमानः अन् उदिच्य स्वसवर्णानां वाचको भवति इति तस्य सूत्रस्य अर्थः। तथा सति अण्प्रत्याहारे ये वर्णाः सन्ति ते वर्णाः स्वसवर्णानां वाचको भवति इति कथ्यते। अकारस्य आकारेण सह सवर्णसंज्ञायाः सत्वात् अ इत्युच्यमाने 18 अकाराणामप्युपस्थितिर्भवति। अकारस्य 18 अकारैः सह स्थानाभ्यन्तरप्रयत्नसाम्यात् अकारस्य 18 अकारैः सवर्णसंज्ञायाः सत्वात् एतत् सूत्रबलात् अ इत्युच्यमाने 18 अकाराणां बोधः। एवं इ इत्युच्यमाने 18 इकाराणां बोधः। उ इत्युच्यमाने 18 उकाराणां बोधः। तथा अण्प्रत्याहार प्रविष्टैः एतैः वर्णैः तत्प्रत्याहार अप्रविष्ट दीर्घप्लुतवर्णानां ग्रहणं भवति। तद्वदेव अकार हकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोः सवर्णसंज्ञायाः सत्वात् अण्प्रत्याहार घटकैः अकारादिभिः वर्णैः तत्प्रत्याहार अप्रविष्ट दीर्घवर्णानां यथा ग्रहणं तद्वदेव हकारादीनाम् अपि अकारादिभिः ग्रहणं स्यात्, येन तेषामपि अच्त्वं सिद्ध्यति। एवं सति दधि हरति दधि षष्ठं दधि सान्द्रम् इत्येतेषु परेषु हकारशकारसकाराणामपि अच्त्वात्
दधि शब्दस्य इकारस्य इकोयनचि इति सूत्रेण यनादेशः प्रसज्येत। एवं च तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्णसंज्ञायाः अणुदित् सूत्रबलेन अतिप्रसक्तौ प्राप्तायां तद्दोष परिहाराय नाज्जलौ इति सूत्रम् आरब्धं पाणिनिना। तथा च अत्र द्वितीयम् अंशं पश्यामः, नाज्जलौ इति सूत्रार्थः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रात् सवर्णम् इति पदम् अनुवर्तते नाज्जलौ इत्यस्मिन् सूत्रे। नाज्जलौ शब्दस्य विग्रहं पश्यामः। आ सहितः अच् आच्, आच् च हल् च आज्झलौ, न आज्झलौ नाज्झलौ। आ शब्दस्य तृतीयैकवचने आ इति रूपं हा हा शब्दवत्। आ सहितः इत्यस्य आकारेण सहितः इत्यर्थः। अत्र सहित शब्दस्य मध्यमपदस्य लोपो भवति। एवं च आच् शब्दे आकारोऽपि प्रश्लिष्टः वर्तते। आकारस्य अचां हल्भिः वर्णैः सह सवर्णसंज्ञा नास्ति इति अस्य सूत्रस्य अर्थः सिद्ध्यति। एवं च अनेन सूत्रेण अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लकारसकारयोः सवर्णसंज्ञायाः निषेधात् अणुदित् सूत्रबलेन अन्प्रत्याहार घटकैः अकारादिभिः वर्णैः हकार शकार शकार सकाराणां ग्रहणं नैव भवति। अतः तेषां वर्णानाम् अच्त्वं नास्ति। तेन पूर्वोक्ताः ये दोषाः धदि हरति धदि षष्ठं दधि सान्द्रं तथा दधि शीतलम् इत्यादिषु स्थलेषु यनादेशस्य दीर्घादेशस्य च प्रसक्तिः उक्ता, ते दोषाश्च वार्यन्ते। अतः नाज्जलौ इति सूत्र निषेधेन पूर्वोक्ताः एते दोषाः वार्यन्ते। इत ऊर्ध्वम् अत्र तृतीयम् अंशमधिकृत्य पश्यामः। अत्र आकारोऽपि प्रश्लिष्टः इत्युक्तम्। तत् किमर्थम्? आकारस्य प्रश्लेषस्य आवश्यकता का इति। नाज्झलौ इति सूत्रे आसहितः अच् आच् इति आकारोऽपि प्रश्लिष्टः। किमर्थम् आकार प्रश्लिष्टः? तत्र आकार प्रश्लेषाभावे आकारस्य हल्भिः वर्णैः सवर्णसंज्ञा निषेधो न स्यात्, प्रत्युत सवर्णसंज्ञा स्यात्। अतः आकारहकारयोः सवर्णसंज्ञायाः अक्षयात् अणुदित् सूत्रेण अन्प्रत्याहार प्रविष्ट हकारेण आकारस्यापि ग्रहणात् हकारोद्देश्यकं कार्यम् आकारस्यापि स्यात्। तथा सति विश्वपा इत्यस्मात् आकारान्तात् पुल्लिङ्गाच् प्रातिपदिकात् भिस् प्रत्यये कृते हकारान्ते शब्दे हकारस्य स्थाने विधीयमानः ढकारादेशः होडः इति सूत्रेण विधीयमानः सः विश्वपा शब्दे विद्यमानस्य आकारस्यापि स्यात्, तेन अनिष्टरूपं स्यात्। अतः एतद्दोष परिहाराय नाज्झलौ इति सूत्रे आसहितः अच् आच् इति आकारोऽपि प्रश्लिष्टः वर्तते। एवं आकारमपि प्रश्लिष्य आकारस्य हकारेण सवर्णसंज्ञा वारिता। अतः हकारेण आकारस्य ग्रहणं नास्ति। अतः हकारोद्देश्यकं कार्यम् आकारस्य नैव भवति। विश्वपाभिः इत्यत्र होडः इति सूत्रेण ढकारादेशश्च वार्यते। अस्मिन् सूत्रे आकार प्रश्लेषे लिंगं किम् इति चतुर्थम् अंशम् अधिकृत्य पश्यामः। नाज्झलौ इत्यत्र द्विधा विग्रहः संभवति। न आज्झलौ नाज्झलौ इत्येकः, न अज्झलौ नाज्झलौ इत्यपरः। एवं स्थितौ न अज्झलौ इति विग्रहे कृतेपि नाज्झलौ इति निर्देशस्य सूपपन्नत्वात् अत्र आकारस्य प्रश्लेषे प्रमाणं किम् इति प्रश्नः समुदेति। यदि आकारः तत्र न प्रश्लिष्टः स्यात् तर्हि हकारोद्देश्यकं कार्यम् आकारस्य च स्यात् इति कारणात् होडः इति सूत्रेण हकारस्य विधीयमानः ढकारादेश आकारस्य स्थाने च स्यात् इति पूर्वस्मिन् अंशे प्रतिपादितम्। एवं सति कालसमयवेलासु तुमुन् इति निर्देशः नोपपद्येत। तत्र सूत्रे आकारस्य स्थाने ढकारेण निर्देष्टव्यमासीत् पाणिनिना, परन्तु तादृश निर्देश अदर्शनात् कालसमयवेलासु इति आकारस्य तत्र श्रवणात् तत्र आकारोऽपि प्रश्लिष्टः इति ज्ञायते, येन हकारेण आकारस्य ग्रहणं नास्ति इत्यायाति। अतएव
कालसमयवेलासु तुमुन् इति सूत्रे वर्तमानस्य आकारस्य स्थाने ढकारादेशो न कृतः इति पाणिनेः निर्देशः सम्यक् उपपन्नो दृश्यते। एवञ्च कालसमयवेलासु तुमुन् इत्यादि निर्देश एव नाज्झलौ इति सूत्रे आकारप्रश्लेषे लिङ्गं भवति। अथ पंचमम् अंशम् अत्र पश्यामः। नाज्झलौ इत्यत्र प्लुतप्रश्लेषः। नाज्झलौ इत्यत्र प्लुताकारोऽपि प्रश्लिष्टो वर्तते इति। नाज्झलौ इत्यत्र दीर्घप्रश्लेषेण आकारहकार्यो सवर्णसंज्ञा वारितेऽपि प्लुतेन हकारस्य सवर्णसंज्ञा अस्त्येव। तर्हि पुनः अनुदित सूत्रबलात् हकारेण प्लुताकारस्यापि ग्रहणं स्यात्। एवं सति हकारस्य इण्त्वेन ग्रहणात् प्लुत आकारोऽपि इण्त्वेन गृह्यते। तथा सति इयासो इत्यत्र गुरोरनृतो अनन्त्यस्यापेगिकस्य प्राचामिति सूत्रेण प्लुते कृते तदुत्तरं सनः सकारस्य इन्कोः आदेश प्रत्ययोः इत्यनेन सूत्रेण मूर्धन्यादेशः स्यात्। परन्तु तत्र प्लुताकारोऽपि प्रश्लिष्टः अस्ति। अतः तत्र इयासो इत्यत्र सकारस्य मूर्धन्यादेशो नास्ति। आकारस्यापि प्लुताकारस्यापि हकारेण सह सवर्णसंज्ञायाः निषेधात् हकारः यद्यपि इन् प्रत्याहार प्रविष्टः तथापि हकारेण प्लुताकारस्य ग्रहणात् प्लुताकारः इन् इति व्यवहर्तुम् अशक्यः। तत्र प्लुताकार प्रश्लिष्टश्चेत् नाज्झलौ इत्यस्मिन् सूत्रे प्लुतस्य श्रवणं कुतो न इति चेद् उच्यते तत्रैव प्रश्लिष्ट दीर्घ आकारेण सह प्लुताकारस्य सवर्णदीर्घेन निर्देशः कृतः वर्तते। प्लुताकारस्य प्रश्लिष्टस्य प्लुताकारस्य प्रश्लिष्टेन दीर्घाकारेण सह अकस्सवर्णे दीर्घ इति सूत्रेण सवर्णदीर्घ क्रियते। अतः पुनः तत्र दीर्घाकार एव अवशिष्टो भवति। अतः प्लुताकारोऽपि तत्र सन्निविष्टः इति कारणात् प्लुताकारस्य हकारस्य च सवर्णसंज्ञा दूरीक्रियते। तेन इयासो इत्यादौ दोषो वार्यते। एतदनन्तरं नाज्झलौ इत्यत्र प्लुतप्रश्लेषे लिङ्गं किम् इति पश्यामः। आकारहकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोः स्थानाभ्यन्तर प्रयत्नैक्यात् सवर्णसंज्ञा अस्ति इति पूर्वं निरूपितम्। परन्तु सूत्रमिदं भाष्यकारेण प्रत्याख्यातम्। तत् कथमिति चेत् ऊष्मवर्णानाम् अज्वर्णानां विवृताभ्यन्तर प्रयत्नैक्यात् अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोश्च सवर्णसंज्ञा प्राप्ता। परन्तु सूत्रमिदं भाष्यकारेण प्रत्याख्यातम्। तत् कथमिति चेत् ऊष्मवर्णानाम् अज्वर्णानां च विवृताभ्यन्तर प्रयत्नैक्यात् अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोः सवर्णसंज्ञा प्राप्ता। भाष्यकारेण हकार शकार शकार सकाराणाम् ईषद्विवृतम् आभ्यन्तर प्रयत्नं तथा अज्वर्णानां विवृतम् आभ्यन्तर प्रयत्नं च अंगीकृत्य प्रयत्न भेदात् अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लिकारसकारयोश्च सवर्णसंज्ञां वारयित्वा सूत्रमिदं प्रत्याख्यातम्। आरंभ प्रत्याख्यानयोः फलाभेदात् सूत्रसत्त्वेपि तत्र दीर्घप्लुतप्रश्लेषः अंगीकर्तव्यः। अन्यथा सूत्रपक्षे तत्र प्लुतप्रश्लेषाभावे प्लुतस्य आकारस्य हकारेण सह सवर्णसंज्ञाया सत्वात् तद्वारणार्थम् अत्र प्लुत आकार प्रश्लेषोऽपि क्रियते इत्युच्यते। यदि प्रत्याख्यानपक्षे तादृशफलस्य अलाभात् प्रत्याख्यानम् असङ्गतं स्यात्। अतः अस्य सूत्रस्य प्रत्याख्यानमेव प्रमाणं भवति यदत्र प्लुतप्रश्लेषोऽपि वर्तते इत्यत्र। एवं च नाज्झलौ इति सूत्रं प्रत्याख्यातं भाष्यकारेण। एतत् प्रत्याख्यान प्रकार एव अत्र प्लुतप्रश्लेषस्यापि लिङ्गम् इति इमान् विषयान् अत्र बोधयित्वा विरमामि।